एष रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रवाचकः उपेन्द्र दाहालः। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्डः भाषते वर्तमान व्यवस्था जनतायाः विपुलाभ्यां बलिदान संघर्षाभ्यां प्राप्ता स्थिति हेतोः एतस्याः विरुद्धे विहिताः अनर्गलाः टीका टिप्पण्यः नानुसरणीयाः। शङ्खधर दिवसस्य अवसरे गतदिने काष्ठमण्डपे आयोजिते कार्यक्रमे प्रधानमन्त्री प्रचण्डः कानिचन तत्त्वानि इदानीं दिवास्वप्नेन विपुलभ्रमस्य विस्तारणस्य अभ्यासे सन्ति परम् एतद् न कदापि पूर्णताम् एतीति अवदत्। प्रधानमन्त्री प्रचण्डः वर्तमान शासन व्यवस्थया जनतायाः सन्तति राज्यस्य सर्वोच्च निकायं प्राप्ता स्थिति चर्चयन् अभासत निर्वाचनस्य माध्यमेन जनतया प्रचितैः जनप्रतिनिधिभिः जनतां प्रति इतोऽपि अधिकम् उत्तरदायित्वं निर्वह्य कार्यसम्पादनस्य आवश्यकता वर्तते। कार्यक्रमे नेपाली कांग्रेस दलस्य नेता प्रकाश मानसिंह अगदत जनतायाः आन्दोलनेन प्राप्तान् अधिकारान् संस्थागतीकृत्य अग्रे वर्धनं वर्तमान आवश्यकता वर्तते। कार्यक्रमे पूर्वमन्त्रिणो जीवराम श्रेष्ठ भीमसेन दास प्रधानौ अधिकारकर्मी मल्लके सुन्दरश्च मन्त्रिपरिषदा मतैक्येन विहित नेपाल संवत्सरस्य सर्वेषु सर्वकारीय प्राविलेखेषु उल्लेखनात्मको निर्णय ऐतिहासिको स्थिति अब्रुवन्। राष्ट्रपतेः रामचन्द्र पौडेलस्य प्रधानमन्त्रिणः पुष्पकमल दाहाल प्रचण्डस्य च मध्ये ह्यो मेलवार्ता अभवत्। शीतलनिवासवर्तिनि राष्ट्रपति कार्यालये सम्पन्ने मेलने राष्ट्रपतिः पौडेलः भूकम्पेन प्रभावितेषु जनपदेषु साहाय्य पुनस्थापनयोः कार्याणि अतिरिक्तं प्रभावकारिणी विधातुं ध्यानम् आकर्षयत्। मेलने राष्ट्रपतेः पौडेलस्य प्रधानमन्त्रिणः प्रचण्डस्य च मध्ये देशस्य सामयिक विषयेऽपि विमर्शनम् अभवदिति राष्ट्रपतेः पौडेलस्य सञ्चार परामर्शदाता किरण पोखरेलः अज्ञापयत्। राष्ट्रपतिः रामचन्द्र पौडेलः कथयति अर्थतन्त्रं चलनशीलं विधातुं निर्माण व्यवसायिनां महत्वपूर्णा भूमिका भवति। एशिया पश्चिम प्रशान्त क्षेत्रयोः 18 राष्ट्राणां निर्माण व्यवसायिनां इफापका नामधेयायाः छत्रसंस्थायाः 47 सम्मेलनं पूर्वेद्यो काठमाण्डपे उद्घाटयन् राष्ट्रपतिः पौडेलः अगदत् प्रत्येकं राष्ट्रस्य आर्थिक विकासाय भौतिक पूर्वाधाराणां महत्वपूर्णा भूमिका भवति। राष्ट्रपति पौडेलः प्रावोचत् जलवायोः परिवर्तनस्य कारणेन वर्धमानां प्राकृतिक विपत्तिं प्रतिकर्तुं भौतिक पूर्वाधाराणां क्षेत्रे कार्यरतैः जनैः विशेष सावधानतायाः अवलम्बनम् आवश्यकं वर्तते। राष्ट्रपति पौडेलः प्राङ्गारोत्सर्जनं न्यूनीकृत्य प्रकृत्यनुकूलानां भौतिक पूर्वाधाराणां निर्माणे क्रियाशीलाः भवितुं सर्वान् अन्वरुणत्। द्वासप्तत्यधिक-द्विसहस्रतम वैक्रमाब्दस्य शक्तिशालिनः भूकम्पस्य कारणेन क्षतिग्रस्तस्य सिंहप्रासादस्य मूलभवनस्य पश्चिमभागस्य पुनर्निर्माणं सम्पन्नं वर्तते। पुनर्निर्मिते एतदीये भवने प्रधानमन्त्रिणः पुष्पकमल दाहाल प्रचण्डस्य नवीन कार्यालयः स्थापितो वर्तते। प्रधानमन्त्री प्रचण्ड ह्यः कार्यालयममुम् उद्घाटयन् कार्यम् आरभ्य च नवीनोत्साहेन आत्मविश्वासेन अग्रे वर्धितव्यमिति अवदत्। 20-शतवर्षीयं प्राचीनं भवनमिदं एतस्य मूल संरचनां यथावत् संस्थाप्य पुनर्निर्मितं वर्तते। कार्यक्रमे नगरीय विकास मन्त्री सीता गुरुङ नवीनस्य प्रधानमन्त्री मन्त्रिपरिषदः कार्यालयस्य प्रबलीकरणकार्यं पूर्णमिति अवदत्। प्रधानमन्त्री पुष्पकमल दाहाल प्रचण्ड भाषते सामाजिक न्यायस्य सुशासनस्य समृद्धश्च पक्षे गृहमन्त्रालयेन सार्थक प्रयासः विहितो वर्तते। गृह प्रशासनस्य नीतिगत सुधारस्य विषये परामर्शं प्रदातुं संघटितया अध्ययन समित्या उपसमिते संयोजकेन सदस्यैश्च सह ह्यो विहिते मेलने प्रधानमन्त्री प्रचण्डः समित्या प्रशासनस्य सुरक्षाया सुधारस्य आवश्यकतायाः प्राथमिकतायाश्च विषयेषु परामर्शनं प्राप्यते इति अपैक्षत। परामर्शनेन सर्वकाराय प्राथमिकता निर्माणार्थं सहयोगः प्राप्स्यते इति अपेक्षितमस्ति प्रधानमन्त्री प्रचण्डः अवोचत्। नेपाल कम्युनिस्ट पार्टी एमाले दलस्य अध्यक्ष केपी शर्मा ओली गदति देशस्य सार्वभौमसत्तायाः स्वाधीनतायाश्च उपरि प्रहारे सत्यपि सर्वकारस्य मौन धारणं राष्ट्रस्य कृते संकटजनिकावस्था वर्तते। दलस्य चासलवर्तिनि केन्द्रीय कार्यालये ह्यः उपविष्टे केन्द्रीय समितेः उपवेशे दलस्य अध्यक्ष ओली वामपन्थीनाम् एकतायाः विषये चर्चा एव क्रियते इत्यतः एवं विषयं न चर्चयितुम् अन्वरुणात्। अध्यक्ष ओली अगदत् एमाले दलस्य नीतिं नेतृत्वञ्च
च स्वीकृत्यैव वामपन्थीनाम् एकता सम्भवति। एमाले दलस्य केन्द्रीय समिते ह्यस्तनोपवेशेन समाजस्य विभिन्न रीत्या विभाजनाय राष्ट्रं दुर्बलयितुं च श्रृङ्खलाबद्ध रूपेण प्रयासः विद्यमानोऽस्तीति निष्कर्षः प्रकाशितो वर्तते। उपवेशेन दलेन असीम मार्गशीर्षमासस्य 14 दिवसे सामाजिक सद्भावस्य राष्ट्रियैकतायाश्च प्रवर्धनस्य उद्देशेन लोकमार्ग केन्द्रितायाः झुलाघाट स्थानात् चिवाभञ्जाङ स्थानं यावत् समृद्ध्यर्थं संकल्प यात्रायाः कार्यतालिका पारितीकृता वर्तते। कृत्रिम भूटानदेशीय शरणार्थी प्रकरणस्य अभियुक्तानां कारावासने प्रेषणस्य काष्ठमण्डप जनपद न्यायालयस्य आदेशस्य विरुद्धे पञ्जीकारितं निवेदनं पाटनवर्तिना उच्च न्यायालयेन विलोकनस्य क्रमे स्थापितमस्ति। न्यायाधीशयोः जनक पाण्डेभिधस्य प्रकाश खरेलस्य च न्यायपीठेन जनपद न्यायालयस्य आदेशस्य विरुद्धे 20 जनैः प्रदत्तेषु निवेदनेषु श्रवणं विलोकनस्य क्रमे स्थापितमस्ति। कतिचित् प्रतिवादिनां पक्षतः विधि व्यवसायिनां विमर्शनं समाप्तं सदपि अधुनापि विमर्शनस्य सञ्चालनात् न्यायिक प्रकरणस्य श्रवणं विलोकनस्य क्रमे अस्तीति पाटनोच्च न्यायालयस्य प्रवक्ता उपरजिस्ट्रार पदीयः तीर्थराज भट्टराई अज्ञापयत्। कृत्रिम भूटानदेशीय शरणार्थी प्रकरणे प्रहरेण निगृहीतानां 20 जनानां मध्ये 17 जनान् काठमाडौँ जनपद न्यायालयेन प्रतिरक्षार्थं कारावासं प्रेषयितुं जनत्रयं न्यासवित्तेन मोचयितुं च आदेशः प्रदत्तः आसीत्। कृत्रिम भूटानदेशीय शरणार्थी प्रकरणस्य 63 प्रतिवादिनां मध्ये 10 जनाः पलायिताः वर्तन्ते। नेपाल समाजवादी दलस्य केन्द्रीय समिते चतुर्थेन पूर्णोपवेशेन समान विचारवद्भिः दलैः एकतायै दलाध्यक्षस्य बाबुराम भट्टराई इत्यस्य संयोजकत्वे दलैकता संयोजन समितिं संघटयितुं निर्णीतं वर्तते। काष्ठमण्डपे ह्यः सम्पन्नेन पूर्णोपवेशेन बृहत् समाजवादी केन्द्रस्य निर्माणाय नेकपा माओवादी केन्द्रेण सह विचार राजनीत्यनुकूलाभिः राजनीतिक शक्तिभिः सह क्रमेण एकतां धर्तुं निर्णीतम् अस्ति। उपवेशेन जाजरकोट भूकम्पेन पीडितानां जनानां साहाय्य पुनस्थापनयोः कृते सर्वकारः अनुरुद्धोऽस्तीति दलमिदं ज्ञापयति। अद्य हरिबोधनी एकादशी हिन्दू धर्मावलम्बिभिः भगवतः विष्णोः पूजाराधना पुरस्सरं व्रतोपवासादिभिः समाद्रियते। पौराणिक कथनानुसारेण पुरा मूरनाम्नो दैत्यस्य आतंकात् देवान् मोचयितुं भगवता विष्णुना महान् संघर्षो विहितः। संघर्षावधौ विश्रान्तिम् अधिगन्तुं बदर्याश्रमे स्थितां हैमवती गुहाम् एत्य निद्रितस्य श्रीविष्णोः शरीरात् उत्पन्नया परमसुन्दर्या कन्यया गादितस्य मूरदैत्यस्य शरीरं पृथिव्यां सशब्दं निपतितं। तस्मादेव शब्दात् हरि उत्थित इति घटनायाः स्मरणे अस्मिन् दिने हरिबोधनी एकादशी सम्मान्यते। अपर पौराणिक मान्यतायाः अनुसारेण आषाढ शुक्लस्य एकादश्याः हरिशयनितः कार्तिक शुक्ल हरिबोधन्येकादशी पर्यन्तं मासचतुष्टयं यावत् भगवान् विष्णुः शेषशयनम् आश्रयति। अस्मिन् अवधौ विहितं चातुर्मास्यानुष्ठानं सातिशयं फलदायी भवतीति विश्वस्यते। अनुष्ठानमेतच्च अस्मिन्नेव दिने समाप्तिमेति। परम्परायाः अनुसारेण आषाढ शुक्लस्य एकादश्यां रोपितानां तुलसी विरुधाम् अस्यां तिथौ विशेषेण पूजनपूर्वकं स्व अनुष्ठानस्य उद्यापनं विधीयते। गतरात्रौ 49 कलोत्तरैकवादने मकवानपुर जनपदस्य चितलाङ स्थानस्य पार्श्ववर्ती क्षेत्रं केन्द्रबिन्दुं निर्माय 0.75 हेक्टर म्याग्निच्यूड मापनस्य भूकम्पः घटित इति राष्ट्रिय भूकम्प मापन केन्द्रं ज्ञापयति। भूकम्पस्य केन्द्रबिन्दोः नैकट्यस्य कारणेन काष्ठमण्डपे भूकम्पनस्य तीव्रवेगः अनुभूतः आसीत्। राष्ट्रिय सभायाः अध्यक्ष गणेश प्रसाद तिमल सिन्हा भाषते विपन्नतायाः निवारणाय सर्वैर्मिलित्वा कार्यं विहितं सद विकासस्य लक्ष्यमधिगन्तुं शक्यते इति समाचाराः।